सभा सुजनैर्वर्धते सभा विदुषां सुभवने तु विशेषः कथनं कुतः कलशप्रायं सुगुरुम् अभिवन्द्य साधून्नपि सभास्थलवरेण्याञ्च नत्वा अग्रेसराम्यहम्। मह्यं प्रदत्त विषयः वस्तुत्व महाकाव्यमे काव्य। अहं कर्नाटकवासी अस्मि। तत्र कर्नाटके मैसूरुनगरे मम वासः, परन्तु मम कार्यक्षेत्रं तु बेङ्गलूरुनगरे कर्नाटकसंस्कृतविश्वविद्यालये वर्तते। अहं तत्र पाठनं तथैव संशोधनकार्ये च निरता अस्मि। कर्नाटकराज्ये नमोस्तु शासन सेवा समित्याः अध्यक्षा च अस्मि। नमोस्तु शासन सेवा समिति संरच्य तत्र बहवः कार्यक्रमाः तत्र योजिताः। प्रथम अधिवेशनस्य यत् कार्यं बृहद्रूपेण तत्र सञ्जातं कर्नाटकराज्ये, तस्य श्रेयः अपि कर्नाटकाय एव लभ्यते इति वक्तुं मुद्यते मन्मनः। वस्तुत्व महाकाव्ये काव्यम्। अहं संस्कृतभाषायाम् अलङ्कारशास्त्रविद्वत् MA, जैनसिद्धान्तविद्वत् MA, साहित्यशास्त्रविद्वत् MA च कृतवती अस्मि। मम PhD अपि जैनाराधनमण्डलानाम् एकम् अध्ययनम् इत्यस्मिन् विषये संस्कृतभाषायामेव तत्र ग्रन्थरचना कृता वर्तते, संशोधनकार्यं च कृतं वर्तते। अतः अद्य मम संशोधना पत्रिका मण्डनम् अपि संस्कृते एव करणीयम् इति अत्र भय्याजी महोदयेन कथितं वर्तते, अक्षय भय्याजी महोदयेन। अतः तेषाम् आग्रहानुसारेण अहं संस्कृतभाषया एव कर्तुम् इच्छामि। काव्य इत्यत्र वस्तुत्व महाकाव्य काव्ये काव्यम्। अत्र काव्यम् इत्यत्र धातुरूपं यदि पश्यामः चेत् कवृधातुः अत्र वर्तते। कवृधातोः अर्थः वर्णना इति। कार्यम् इति चेत् वर्णनास्वरूपम् इति काव्यस्य निष्पत्तिः भवति। भाषायाः कलात्मक परमसिद्धेः लेखनरूपमेव काव्यं। नैकाः काव्यस्वरूपविवेचनं कथितवन्तः। उदाहरणतया भामहः तस्य काव्यालङ्कारे शब्दार्थसहितौ काव्यमिति, सप्तमशतमाने दण्डिः तस्य काव्यादर्शे काव्यं स्फुरदलङ्कारः गुणावदोषवर्जितः इत्युक्त्वा गुणसौन्दर्यदोषरहितशब्दानां समूहः काव्यमिति वर्णितं चेत्, वामनः रीतिरात्मा काव्यस्य इत्युक्त्वा काव्ये शब्द अर्थ गुण अलङ्कार रस ध्वनि रीति प्रमुखतया भवितव्यम् इति कथितं चेत् काव्यस्य आत्मा ध्वनिः इति आनन्दवर्धनः कथितवान्। सहृदयस्य हृदयाह्लादि शब्दार्थमयत्वमेव काव्यलक्षणम् इति कथितं चेत् कुन्तकः वक्रोक्तिजीवितग्रन्थे शब्दार्थसहितौ काव्यमिति वक्रकवि व्यापारशालिनी बन्धे व्यवस्थितौ काव्यं तदिदाह्लादकारिणी इति कथितं। मम्मटः तददोषौ शब्दार्थौ सगुणावनलङ्कृति पुनः क्वापि इति दोषरहित गुणसहित शब्दार्थयुतं काव्यं भवितव्यं। तत्र स्फुटरूपेण अलङ्काराः न भवन्ति चेतदपि न चिन्तनीयम् इति तैः कथितं। विश्वनाथस्तु साहित्यदर्पणे वाक्यं रसात्मकं काव्यं कथितवान् चेत् ध्वनि केव प्राधान्येन काव्यमिति स्थितमिति अभिनवगुप्तेन प्रतिपादितं। रमणीयार्थप्रतिपादकः शब्दकाव्यमिति जगन्नाथपण्डितेन प्रतिपादितं। जैनाचार्याः प्रथमशताब्दी आरम्भात् एतावत्पर्यन्तं निरन्तरेण काव्ये तेषां मनं निमज्य सिद्धान्तान् काव्यद्वारा प्रतिपादयन्तः सन्ति। काव्यस्य लक्षणान् रस अलङ्कार
ರೀತಿ, ಧ್ವನಿ, ವಕ್ರೋಕ್ತಿ इति पञ्चप्रकारेण विभक्तुं शक्यते। पुनः तत्र कवेः दृष्ट्वा अथवा विमर्शकाणां काव्यपरीक्षां दृष्ट्वा द्विविधप्रकारेण पुनः लक्षणं कथ्यते। शब्दप्राधान्य, अर्थप्राधान्य अथवा उभयप्राधान्यतया काव्यलक्षणं त्रिविधरूपेण द्रष्टुं शक्यते। पंचस्तरेषु भारतीय काव्यमीमांसकाः काव्यं दृष्टवन्तः। एकं रसरीत्या, अनन्तरम् अलङ्काररीत्या, रीतिरीत्या, ध्वनिरीत्या, वक्रोक्तिरीत्या, अनुमान, औचित्य एवं प्रकारेण भारतीय काव्यमीमांसकाः तेषां दृष्टिं काव्यविषये स्थापितवन्तः सन्ति। अत्र यदा वस्तुत्वम् इति महाकाव्यं यदस्ति तत्र वस्तुत्व इति शब्दे वसति, वस्तु, वस् इति धातुः वर्तते। वस् धातुः, वस् धातु इति चेत् तत्र भवना एव वस् इति कथ्यते। कस्य भवनं, किं भवनम् इति चेत् लोके समस्तं यदस्ति तत्सर्वं वस्तु इत्येव कथ्यते। यथा मनुष्यः, मनुष्यत्वं तादृशमेव लोके यदस्ति तस्य तस्मिन् भवनमेव तत्र त्व इति प्रतिपादनं भवति। यतोहि दूरात् वयं पश्यामः, आत्मनि यदि पश्यामः चेत् अन्तः प्रविश्य एतत् इति सम्बोधनं भवति। परन्तु यदा वयं परं पश्यामः चेत् तत् त्वा इति तत्र सम्बोधनं भवति। तादृशरूपेण यदा वस्तुविषये कथनं भवति तत् कदाचित् आत्मनः विषये अपि भवति चेत् तत्र एतत् इति सम्बोधनं भवति चेत् वस्तु इति पररूपेण पश्यामः चेत् वस्तुत्व त्व इति तत्र उपयुज्य तस्य गुणकथनं भवति इति वक्तुं शक्नुमः। इत्युक्ते लोके ये सन्ति ते सर्वे वस्तुनः, तानि सर्वाणि वस्तुनः इत्येव कथयितुं शक्यते। अत्र यदा वस्तुत्वमहाकाव्यं मह्यं PDF द्वारा भैयाजी द्वारा प्रेषितम्, अनन्तरं संयोजकैः प्रेषितं, तदानीं काव्यविषये तु मम मनः अतीव आह्लादजनकः भवति। अहमपि काव्यं रचयन्ती भवामि, तदर्थं काव्यं पठन्ती आसं, परन्तु अत्र संशोधनं किं करणीयं, पत्रिकामण्डनं किमर्थं करणीयम् इति प्रश्नः जागृतः। यदा तादृशप्रश्नं स्थापयित्वा पुनः यदा काव्यं अपठं तदानीं बहवः अंशाः मम कृते तत्र दृष्टाः। तदानीं कदाचित् अहं यदा पठन्ती आसं तदानीं लोकस्य विषयः एव यथा अस्ति तथैव प्रतिपादितम् इति दृष्टं चेत् कदाचित् आचार्यमहोदयः यथा तत्र दिव्यध्वन्या तीर्थङ्करैः कथनसमये अहो अहा जीवा इत्यादिकं न प्रयुक्तं, यद् यथा अस्ति तथैव प्रतिपादितं, तथैव कथितं, प्रतिपादितं न कथितं। तादृशमेव यदा काव्यं पठन्ती आसं चेत् तदानीं कदाचित् यथा दिव्यध्वनिरेव पुनः अत्र आगमनं भवदस्ति इति अहं चिन्तयन्ती आसम्। अनुक्षणं तत्र पुनरेकशब्दः मिलितः, अहो। तदानीं पुनः जागृता अहं, किम् एतत्? यदा शान्तरसे निमज्जा अहमपि तत्र निर्वेदभावनया प्रायः अभ्यसन्ती आसं काव्यम्। अनुक्षणं यदा अहो इति आगतम्, अरे शान्तरसमध्ये कुतः करुणारसः अत्र निस्सरितः इति मम चिन्तनं पुनः जागृतं। पुनः यदा मुनीन् सम्बोध्य
किं कुर्वन्तः सन्ति इति तान् पृच्छन्तः सन्ति। भवन्तः तु महाव्रतधारिणः, अथापि परद्रव्ये भवतः मनः वर्तते, कथं कुतः इति यदा आचार्याणां प्रश्नः उत्पन्नः, पुनः तत्र करुणारसेन सार्धं वीररसः अपि इतस्ततः सञ्चार्यमाण्या आगत्य गच्छन्तः सन्ति वा इति मम मनसि प्रश्नाः उद्भूताः। तादृशप्रश्नाः यदा उद्भूताः तान् संगृह्य केचन अत्र प्रस्तुतीकरणार्थं स्थिता अस्मि। केवलं नाममात्रेण PhD स्यात्, परन्तु श्रुतज्ञाने न। नाममात्रेण विद्वत् स्यात्, डॉक्टरेट् स्यात्, परन्तु केवलज्ञानसम्पन्ना न। अतः मया अपि प्रायः अवगमनसमये कथनसमये दोषाः भवन्ति एव। तान् सर्वान् शृण्वन्तः माम् अपि करुणारसया पश्यन्तः शृण्वन्तु इति प्रार्थयामि अहम्। चैतन्य जड़ वस्तु का अधिष्ठान, व्यवहार से लोकाकाश, परमार्थ से प्रत्येक वस्तु स्वप्रतिष्ठित जान। उभय वस्तु में जीव पुद्गल का मिश्रण संसार, युगल वस्तु का मिश्रण तब तक संसार में भ्रमणशील। जीव पुद्गल कर्म का पूर्ण पृथकीकरण, मोक्ष तत्व का उद्घाटन। कर्म शून्य चैतन्य वस्तु सिद्ध शुद्ध निरंजन अविनाशी लोकाग्रवासी। साक्षात् अस्मान् कर्म अस्माकं ये कर्मणः सन्ति अस्माकं अन्तः तान् नाशयित्वा लोकाग्रे वसितुं प्रचोदयति एते शब्दाः। ईदृशरूपेण कथयित्वा चैतन्य वस्तु जड़ वस्तु तस्य अवस्थान कार्य परिणामांच दर्शयित्वा अत्र गूढ़ार्थं शब्दद्वारा प्रकटितवन्तः इति अहं चिन्तयामि। परन्तु आचार्यैः कथ्यमानं वर्तते, बोध्यमानं वर्तते इति चेत् पुनः परे गमनं भवति इति अविचिन्त्य अहं केवलं काव्ये एव निमग्ना भूता आसम्। ये इदं पठन्ति चेत् वीररसम् उत्पद्यन्ते तेषां मनसि, तदानीं अरे वयं कुत्र स्मः, अस्माभिः किं करणीयं, जागृताः भवामः इति अन्तर्मनः यदि प्रचोदितं चेत् कथयति, तदानीं शत्रोः उत्कर्षः द्वाभ्याम् उत्पन्न दुर्दशां दृष्ट्वा तस्य नाशार्थं हृदये यद् उत्साहः वैराग्यं प्रति तत्र गच्छति, तादृश बहवः भावना उत्पद्यते चेत् तदानीं यस्य कथनं यादृशशैल्या वर्तते तत्तु धर्मवीर वीररसस्य प्राधानतया तत्रापि धर्मवीर इत्येव अत्र कथयितुं शक्यते। अत्र रसतु वीररसं वर्तते। स्थायी भाव उत्साहः, संचारी भाव आवेग हर्ष गर्व इत्यादिकम् ईदृशरूपेण अहं बहून् संगृह्य अत्र आनीता अस्मि। परन्तु समयाभावस्य कारणात् अत्रैव विरमितुं प्रयत्नं करोमि। परन्तु यदि संगृह्य मया कथनीयं चेत् काव्यं यदा पठितम् 18 नियमाः महाकाव्यस्य ये सन्ति तान् अपि पुनः पुनः मया पठितं। कथं महाकाव्यम् इति वक्तुं शक्यते, न वक्तुं शक्यते वा, यदि वक्तुं शक्यते चेत् ते अंशाः अत्र वर्तन्ते वा, तादृश यथा ध्वन्यालोकस्य कविः वदति, आचार्यः वदति ध्वनिरेव आत्मा इति, अत्र ध्वनिः उत्पद्यमानः वर्तते वा इति बहुवारं पुनः पुनः परिशील्य सत्यं वस्तुत्व महाकाव्यं तु ध्वनि एव इति मया अङ्गीकृतम् अनुभूतं च। अतः ईदृश महाकाव्यं समाजाय प्रदाय अस्माकम् उपरि बहुपकारम् आचार्यैः अस्मिन् शतमाने अपि कृतम् इति वारं वारं सर्वान् नमस्कृत्य आचार्यै परमनमस्कारं करोमि।
डॉक्टर तेजस्विनी मैसूर ने अति सुंदर आलेख पढ़ा। इनकी प्रतिभा का द्योतक है कि इनको बहुत कम समय दिया गया। नहीं पढ़ने के लिए जो आपको PDF भेजा और कागज़ भेजे उसके लिए बहुत अधिक समय नहीं था, लेकिन इतने समय में भी आपने इतना सुंदर आलेख तैयार किया, इसके लिए आप धन्यवाद के पात्र हैं। किसी को कोई जिज्ञासा हो? जिज्ञासा का ही अगर मुझे 2 मिनट दे देते तो और पढ़ लेती थी मैं। ठीक है, चलिए। धन्यवाद। अगले वक्ता के रूप